ദശകം 12 വരാഹവതാരം. स्वायम्भुवो मनुरधो जनसर्गशीलो दृष्ट्वा महिमसमये सलिले निमग्नाम् स्रष्टारमाभशरणं भवदङ्क्रिसेवा तुष्टाशयं मुनिजनैः सकसत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कदिदो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्दीत् हा हा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणं यथोऽस्य नासापुडात् समभवः शिशुकोलरूपी अङ्गुष्टमात्र वपुरुत्पतित पुरस्तात् भूयोदकुम्भिसदृशः समजृम्भदास्त्वम् अभ्रे तदाविदमुदीक्ष्य भवन्दमुच्चैः विस्मेरदां विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किडिरुत्थितो मे नासापुडात् किमु भवेदजिदस्य माया इत्थं विचिन्तयति धारति शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तं ते निनादुपकर्ण्य जनस्तपस्ता सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रः हर्षुलमना परिणद्य भूयः तोदाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूररो मा प्रोतक्तिक्तबालधिरवाङ्मुखघोरकोणः तूर्णप्रदीर्णजलदः परिपूर्णदक्ष्णाम् स्तोतृन्मुनीन् शिशिरयन्नवतेरिधत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां चडिति कूडकिडिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेडान् दंष्ट्राङ्गुरेण वसुधामददासलीलम् अभ्यन्तरन्न ददरां दशलाग्रलग्नम् उस्ताङ्गुराङ्गित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराकवपुरीश्वर पाहि रोगात्। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।